ॐ परमात्मने नमः अथ चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवी एवं परम्परा निमं राजर्षयो विदुः सकाले नेहमहता योगो नष्टः परन्तप स एवायं मयातीत्य योगः प्रोक्तः पुरातनः भक्तोऽस्ति मे चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेदसर्वणि न त्वं वेत्थपरन्तप अजोऽपि सन् वेयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्मकर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन वीतरागभयक्रोधा, मन्मया बहवो ज्ञानतपसा मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मान वर्तन्ते पार्थ पार्थसर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभाकशः तस्य करतारमपि मां विद्यकरतारमव्ययम् न मां कर्माणि निम्पन्ति न मे कर्मफले स्पृहा इति मां योभिजानाति कर्मभिरन सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वैपूर्वतरं कृतं किं कर् किं कर्म किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभा कर्मणो यपि बोद्धव्यम् बोद्धव्यं च विकर्मः अकर्मणश्च बोद्धव्यं गहनाकर्मणो गतिः कर्मण्यकर्मयः पश्ये दकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कर्म कृस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकरमाणं तमाहु पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिहं यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमात्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञम् यज्ञेनैवोपजुहति श्रोत्रादीनीन्द्रियाणि अन्ये संयमाग्निषु शब्दादीनि विषयानन्य इन्द्रियाग्निषु जुहति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुहति ज्ञानदीपेते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्ततापरे स्वाध्यायज्ञानयज्ञाश्च यतय संशितव्रताः अपाने जुहते प्राणम् प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहार णेषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञक्षपितकल्मषा यज्ञशिष्टामृतभुजो यान्ति ब्रह्मा सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणामुखे कर्मजान् विद्धितान् सर्वा नैवं ज्ञात्वा विमोक्ष्यसि श्रेयान्द्रव्यमयाद्यज्ञा परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिन यज्ञात्वा न पुनरमोह मेवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथोमि अपि चेदसि पापेभ्य सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव ऋजिनं सन्तरिष्यसि यथेधांसि समिद्धोऽग्निर्भस्मसात्कुरुतेऽर्जुना ज्ञानाग्नि भस्मसात् भस्मसात्कुरुते तथा दाने न हि ज्ञानेन सदृशं पवित्रामिह विद्यते तत् स्वयं योगसंसिद्ध काले नात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परा संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्ति मचिरेणाधिगच्छति ज्ञश्चाश्रद्दधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणम् ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद् ज्ञानसम्भूतम् हृत्स्थं ज्ञानासिनात्मनः चित्वेनं संशयं योग भारत ॐ तत्सदिति श्रीमाद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः हरिः ॐ तत्सत्